गुड मॉर्निंग, हर हर महादेव, जय सोमनाथ, जय महाकाल। श्रावण मास 2025 अभी चल रहा है एंड हर साल सिंस लास्ट 2 इयर्स मैं श्रावण मास में महादेव की पूजा करने जाता हूँ, रुद्री करने जाता हूँ। तो इस साल भी मैं अभी रुद्री करने जा रहा हूँ। महादेव की पूरी पूजा 1 घंटे तक ये रुद्री पूजा चलती है। इसी श्रावण मास के दौरान May Mahadev, Lord Bholenath bless each and every one of you, your loved ones, your family, your relatives. आपकी सारी मनोकामना पूर्ण हो। इस वीडियो में बने रहिए पूरे एंड तक। पूरे 1 घंटे की वीडियो है एंड सारे व्यूअर्स को एक ऑनलाइन दर्शन हो सके, पूरी रुद्री पूजा कैसे होती है महादेव की, वो एक लाभ बेनिफिट मिल सके, आपको एक ज्ञान मिल सके। तो बोलिए एक साथ हर हर महादेव। श्री सोमनाथ महादेव की जय। हरि ओम। स्वस्ति न इंद्रो रजस्रवा स्वस्ति न भूर्गा विश्ववेदा स्वस्ति नस्तारक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। नमो स्वनन्दाय सहस्रमूर्ते सहस्रपादाक्षिशिरुर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमो नमो वाङ्मनसादिभूमये नमो नमो वाङ्मनसेक भूमये नमो नमो नन्दनदेक सिन्धवे न धर्मनिष्ठोत्मनिचात्मवेदै न भक्तिमं तश्चरणारविन्दे अकिञ्चनो नन्यगतिशरण्यं तत्पादमूलं शरणं प्रपद्ये। 3 વખત નીચે પાણી મૂકી દેવાનું। ઓમ ભૂ પુનાતુ ઓમ ભૂ પુનાતુ ઓમ સ્વ પુનાતુ ઇતિ હસ્તપક્ષાલમ બે હાથ જોડી રાખવા। વક્રતુંડ મહાકાય सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायति योगिनं कामदं मोक्षदं चैव ओंकाराय नमो नमः। पोतपोताना गुरुનું ધ્યાન ધરવું। ગુરુર્બ્રહ્મા ગુરુર્વિષ્ણુ गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। श्रीमन्महागणाधिपते नमः। परम गुरुभ्यो नमः। परमेष्टि गुरुभ्यो नमः। इष्ट देवताभ्यो नमः। स्थान देवताभ्यो नमः। वास्तु देवताभ्यो नमः। कुल देवताभ्यो नमः। ग्राम देवताभ्यो नमः। वाणी हिरण्यगर्भाभ्यां नमः। सचिपुरधराभ्यां नमः। उमा महेश्वराभ्यां नमः। लक्ष्मी नारायणाभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। दीर्घमस्तु पुण्यपुण्याहं दीर्घमायुष भवन्तो भवन्तो पुण्यपुण्याहं दीर्घमायुष सुमुखसे कदन्तश्च कपिलो गजकर्णक लंबोदर विघ्नविघ्नाशो गणाधिपते नमः। धूम्रकेतु गणाध्यक्षो बालचन्द्रो गजानन। द्वादशैतानि नामानि य पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे विघ्नतस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदन अभिस्पार्थ सिद्धार्थ पूजितो यासुरासुरे सर्वविघ्नहर तस्मै गणाधिपते नमः। सर्वमांगल्य मांगल्ये शिवे सर्वादिसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। सर्वदां सर्वकार्येषु नास्ति तेषां मंगलम् येषां हृदय भगवान् मंगलाय तनोहरि। तदेव लग्नां सुदिनां तदेव ताराबलं चान्द्रबलं तदेव विद्याबलं देवबलं तदेव
लक्ष्मीपते ते दियुगं स्मरामि लाभस्तेषां जयस्तेषां कुशस्तेषां पराजय एषमिदवस्तामोरधियस्तु जनार्दनं यत्र योगेश्वर कृष्ण यत्र पार्थो धनुधर तत्र शिवजुर्भूतिधुवानि तिर्मितिर्मम सर्वेषां रब्धकार्येषु त्रैभुवनेश्वरां देवादिसन्तु न ब्रह्मेशान धनार्दनं विनायकं गुरुर्भानु ब्रह्मा विष्णु महेश्वरां सरस्वती प्रणमाद्यो सर्वकार्यार्थसिद्धे आत्मा पाणी धोबी રાખવાનું ઓમ વિષ્ણોર્વિષ્ણોર્વિષ્ણોર્વિષ્ણોર્વિષ્ણોર્વિષ્ણોર શ્રીમદ ભગવત મહાપુરુષ આદિ બ્રાહ્મણો શ્રી શ્વેતવારા કલ્પે વૈવસ્તન મંત્ર્યાચ વિધિ કલ્પ સંતરણે ભારત વર્ષે ભરતખંડે જમ્મુદીપે રામ ક્ષેત્રે પરશુરામ ક્ષેત્રે દંડકા દેશે ગુર્જર દેશે સૌરાષ્ટ્ર દેશે ભાવનગરે આનંદનગરે સોમનાથ મહાદેવ મંદિરે દેવતા પૂજનમ શિવ પૂજનમ મહામ કરીશે ડાબા હાથમાં ચોખા ઊભી રાખવા માટે જમણા ડાકી દેવરા પસંતો એ ભૂતા ભૂમિ સંસ્થિતા એ ભૂતા વિઘ્ન કરતા છે ન સંતુ શિવાજ્ઞામ આપક્રામાંતો ભૂતાની પિશાચા સર્વસો દિશેમ સર્વેશામ વિરોધેન પૂજા કર્મ સમારંભે ચારે બાજુ નાખી દેવા ડાબો પગ 3 વખત વિષ્ણવે નમઃ વિષ્ણવે નમઃ વિષ્ણવે નમઃ ભય શત્રુ રોગ વિનાશનમ આંખે પાણી રેડું નેત્રોદક સ્પર્શનમ પૃથ્વીની પૂજા કરી પૃથ્વી ઉપર પાણી થાય પૃથ્વીના દેતા મહાદેવી પવિત્ર કરું ચાસનમ ચોખાની ઢગલી કરો ઉપર કળશ મૂકી દેવો આકાશમાંથી ગંગા ઉતરી ભાવના કરી હુક નાખી દેવો ગંગે ચમને ચ ગોદાવરી સરસ્વતી નર્મદે સિંધુ કાવેરી જલેબીનો ઓમ ભૂર્ભુવસ્વ અસ્મિન કળશો વમણાય સાંગાય સબ્રવાય આવાનમ સાપયામી કળશ મૂકે હાથ રાખો કળશ મૂકે વિષ્ણુ કંઠે રુદ્ર સમાસિતા મૂલે તો સીધા મધ્ય માતુ ગુણાસુરા કુક્ષોટુ સાગરા સર્વે સપ્ત વસુંધરા ઋગ્વેદ યજુર્વેદ સામવેદ અર્થવદ અંગે સદા કળશામો જમાતિતા ગાયત્રી ચાત્ર સાવિત્રી શાંતિ પુષ્ટિ કરતા આયાન તુમો શાંત દુષ્કર કાળકા ગંગે ચમને ચ ગોદાવરી સરસ્વતી નર્મદે સિંધુ કાવેરી જલિમ બ્રહ્માંડો તિષ્ઠન તેને સત્યનમય દેવ તીર્થ દેવો દિવાકર કળશને ચારે બાજુ ચારે દિશામાં ચાંદલા કરી દેવા પૂર્વે ઋગ્વેદાય નમઃ દક્ષિણે યજુર્વેદાય નમઃ પશ્ચિમે સામવેદાય નમઃ ઉત્તરે અથર્વેદાય નમઃ કળશની અંદર નાખી દે કળ મધ્ય બપામ વમ વરુણાય નમઃ કળશની ઉપર મચ્છ આકૃતિ બનાવી 8 વખત બોલ્યો વમ વરુણાય નમઃ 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 અબીર ગુલાલ કળશમાં નાખી દો કળશા દિવસાભ્યો નમઃ વસ્ત્રોપવસ્ત્રમ સમર્પયામિ નમઃ કળશા દિવસાભ્યો નમઃ ગંધનમ સમર્પયામિ નમઃ કળશા દિવસાભ્યો નમઃ અક્ષતામ ચોખા નાખી દે અક્ષતામ સમર્પયામિ નમઃ ચંદનવાળું ફૂલ કરી નાખવું સર્વોપચારાર્થે ગંધાત પુષ્પમ સમર્પયામિ નમસ્કારામ કરોમિ ગંગા સિંધુ સરસ્વતી ચ યમુના ગોદાવરી નર્મદા કાવેરી સરયો મહેન્દ્ર તનયા ચરમાવતી વેદિકા ક્ષિપ્રા વેદવતી મહાસુર નદી ખ્યાતા દયા ગંડકી પૂર્ણામ પૂર્ણ જલે સમુદ્ર સહિતામ કુર્વંતુ મે મંગલમ ઉષ્ણોદકમ ડાબા હાથમાં પાણી થોભી રાખી જમણા હાથથી પૂજા સામગ્રી રૂપે પાણી છાંટી દેવું આપો હિષ્ટામયો ભુવસ્થાન ઉર્ધતણે મહેરણાય ચક્ષસે જો શિવમોર સતશભાજ એન ઉષતિરીવ માતરઃ તસ્મા અરંગા જેને પોતાની પાસે છાંટી દેવું પવિત્રો પવિત્રો વા સર્વાવસ્થાનગત વિવાહ યસ્મરે પુંડરીકાક્ષ ભાયાંતર શુચિ સૂર્ય પૂજનમ હાથમાં ફૂલ ચોકતો આ કૃષ્ણેન રજસા વર્તમાનો નિવેશંત વૃચંજ હિરણેન રથેન સવિતા જાતિ ભુવનાનિ પતિતમ ધ્યેયં સદા સવિતુમંડલ મધ્યવર્તી નારાયણ સરસિતા શનિ સન્નવિષ્ટ કેયુ ભગવાન મકર કુંડળવાન કિરીટે હારે હિરણ્યમવભૂષત શંખચક્ર મિત્રાય નમ રવ્યે નમ સૂર્યાય નમ ભાન્વે નમ ખગાય નમ પૂષણે નમ હિરણગર્ભાય નમ મરીચે નમ સાવિત્રાય નમ અર્કાય નમ ભાસ્કરાય નમ ઓમ ભૂર્ભુવસ્વ સવિતુ સૂર્યનારાયણ દેવતાય સર્વોપચારાર્થે ગંધાદ પુષ્પમ સમર્પયામિ નમસ્કારામ કરોમિ દીપ પૂજનમ ફરીવાર હાથમાં ફૂટો કરો શુભમ કરોતુ કલ્યાણમ આરોગ્ય ધન સંપદામ
शत्रुबुद्धे विनाशाय दीपज्योति नमोस्तुते। दीपज्योति परब्रह्म दीपज्योतिर्धनार्दनम दीपो हरतु मे पापम। दीपदेवताय नमः। आवाहनं स्थापयामि। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। घण्टापूजनं समर्पयामि। घण्टात् गरुडा आव्यामि स्थापयामि। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। शंखपूजनं महाशंखदेवताय नमः। आवाहनं स्थापयामि। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। सर्पपूजनं महासर्पदेवताय नमः। आवाहनं स्थापयामि। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। नंदीपूजनं समर्पयामि। कश्यपपूजनं समर्पयामि। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। शनि महाराजનું ધ્યાન દે શનિશ્ચરાય નમઃ। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। हनुमानजी महाराजનું ધ્યાન દે मनोजवां मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। हनुमन्ते नमः। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। फरीवार आत्मा पूजो करवे रामचंद्र भगवानનું ધ્યાન દે શ્રી રામ રામ રામેતિ रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री रामचंद्राय नमः। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। फरीवार आत्मा फूल चोकर उभी आपका कृष्ण भगवानનું ધ્યાન દે कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णदेवताय नमः। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। पार्वती माताનું ધ્યાન ધરીએ। हाथમાં ફૂલ ચોકત ઉભી રાખવા। नमो देव्ये महादेव्ये शिवाय सतत नमः। नमः प्रकोतिर्भद्राय नियता प्रणदास्वदां। पार्वती माताय नमः। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। परिवार हाथમાં ફૂલ ચોકર પોતાના કુળદેવીને યાદ કરવા। પોતાના કુળદેવ નામ લેવું। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। कुलदेव्यै नमः। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। फरीवार हाथમાં ફૂલ ચોકર ઉભી રાખવા। ગંગા માતાનું ધ્યાન કે નમામિ ગંગે તવ પાદ પંકજમ सुरासुरेन्द्रिदिव्य रूपम भुक्ति च मुक्ति च ददासि नित्यं भावानुसारेण सदा नरणं। गंगा माताय नमः। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। फरीवार हाथમાં ફૂલ ચોકર ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। वेदमाता गायत्री नमः। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। फरीवार हाथમાં ફૂલ ચોકર વિષ્ણુ ભગવાનનું ધ્યાન દે શાંતાકારं ભુજગશયनं પદ્મનાભं સુરેશं વિશ્વાધારं ગગનસદૃશं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरणं सर्वलोकैकनाथ। चतुर्भुज विष्णवे नमः। सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि। नमस्कारां करोमि। फरीवार हाथમાં ફૂલ ચોકર પોતાના પિતૃને યાદ કરવા। ત્વમેવ માતા ચ પિતા ત્વમેવ त्वमेव बन्धो च गुरुर्त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं
मम देव देव पितृदेवताय नमः सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि नमस्कारां करोमि गणपति पूजनम् श्वेतांगां श्वेतवस्त्रां सितुमगणे पूजितं श्वेतगन्धे क्षीराब्धौ रत्नदीपे सुरतलुमले रत्नसिंहासनां तां दौर्भे पाशाङ्कुशां जां भयवर्धतं चन्द्रमौलिति नेत्रां ध्याये शाञ्चार्थमीशां गणपतिममल श्री समेत प्रसन्नं भूर्भुवस्व सिद्धिबुद्धिसहिताय महागणपतये नमः सर्वोपचारार्थे गन्धात् पुष्पं समर्पयामि नमस्कारां करोमि प्रणम्यां शिरसा देवं गौरीपुत्रं विनायकं भक्तावास स्मरे नित्य आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तं विघ्नराजं च धूम्रवर्णं तथाश्रमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशेर्तु गजानन द्वादशेर्तानि नामानि त्रिसञ्जय पठेन्नर न च विघ्नं भयतस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भीमासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशय अष्टेभ्यो ब्राह्मणेभ्योश्च लिखित्वाय समर्पयेत् तस्य विद्यात् भवेत् सर्व गणेश सप्रसाद इति श्री नारद पुराणे संकटनाशन गणेश संभ्रमा विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्हिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते सिद्धिबुद्धिसहिताय महागणपतये नमः सर्वोपचारार्थे गन्ध पुष्पं समर्पयामि नमस्कारां करोमि गणपतये नमो नमः सिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बाप्पा मोरया गणपतये नमो नमः सिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बाप्पा मोरया गणपतये नमो नमः सिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बाप्पा मोरया बोलिए श्री गजानन गणपति महाराज की जय शिव पूजनम वंदे देव उमापते सुर गुरु वंदे जगत् कारणम वंदे पन्नकभूषणं मृगधरं वंदे पशूनां पति वंदे सूर्यशशाङ्कवयनिनयनं वंदे मुकुन्द प्रिया वंदे भक्तजनातयं च वरदं वंदे शिवं शंकरं भूर्भुवस्व शंभु सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव पूजनं महांकरी ओं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्ष्यमामृतात् ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्ष्यमामृतात् ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनात् मृत्युमुक्ष्यमामृतात् ભગવાનની ઉપર 3 વખત જળ ચડાવી દેવાનું વાર્ઘ્યમ સમર્પયામિ નમઃ પાદ્યોપાદ્યમ સમર્પયામિ નમઃ આચમનીયમ સમર્પયામિ ઓમ ભૂર્ભુવસ્વ સાંબ સદાશિવાય મૃત્યુંજય મહાદેવાય નમઃ સોમનાથ મહાદેવ આર્ઘ્યમ સમર્પયામિ નમઃ પાદ્યોપાદ્યમ સમર્પયામિ નમઃ આચમનીયમ સમર્પયામિ
ततो वरुणस्नानं समर्पयामि पंचामृतस्नानम् ओम भूर्भुवस्वः स्वं सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव पंचामृतस्नानं समर्पयामि पयस्नानं समर्पयामि दधिस्नानं समर्पयामि घृतस्नानं समर्पयामि मधुस्नानं समर्पयामि शर्करास्नानं समर्पयामि गन्धोदकस्नानं समर्पयामि तीर्थोदकस्नानं समर्पयामि ऊर्ध्वव्रतस्नानं समर्पयामि पंचामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं समर्पयामि ओम भूर्भुवस्वः स्वं सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव वस्त्रोपवस्त्रं समर्पयामि नमः यज्ञोपवीतां समर्पयामि भगवान चंदन श्रीखंडम चंदनम जैव नानागंधविलेपनम सुरशिष्टम चंदनम प्रतिगयताम् अबिलंच गुलालंच सुभाचंदनमेव च नानाविधि प्रकारेण पूजितं परमेश्वर भस्मं समर्पयामि ओम भूर्भुवस्वः स्वं सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव भस्मं समर्पयामि चोखा तड़े अक्षतां समर्पयामि ऋतुकालो भवानी फूल ऋतुकालो भवानी पुष्पाणि समर्पयामि पुष्पमालां समर्पयामि बिलिपत्राणि समर्पयामि निवेद्यं निवेदयामि निवेद्यमाने साथे करवा ओम नमः शिवाय इति पंचाक्षर मंत्रेण मोक्षनिधि ध्यान मुद्रां समर्पयामि इति ग्रास मुद्रां समर्पयामि ओम प्राणाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा भोजतां परमेश्वर चार वखत नीचे पाणी मूकी देवानुं मध्य पानीयं समर्पयामि हस्तपक्षालं समर्पयामि मुखपक्षालं समर्पयामि करोदा नमस्कारां समर्पयामि मुखे आचमनीयं समर्पयामि ऊत्रे निर्माल्य भगवाननी उपरथी फूलनी पाकड़ी लई आंखे अडाड़ी सूंघी एक बाजू मूकी देवुं ऊत्रे निर्माल्य पुनः अभिषेक पहेला दूध अने पछी पाणीथी ओम भूर्भुवः स्वः स्वं सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव अभिषेक स्नानं समर्पयामि पहला दूध ने पाછી पाणी दे हरे ओम महात्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात् हरे ओम सहस्ररेखा पुरुषः सहस्राक्ष सहस्रपात स भूमिगुं सर्वं दशिदशाङ्गुलम् पुरुष एवेदग्गुं सर्वं यद्भूतं यत् भाव्यं ऊतं जतन्नेनातिरोहति एतावान् स महिमा तो जायां स पुरुषः पादौ स विश्वा भूतानि दिपादशामृतं दिवि दिपादौर्धौ देत्पुरुषः पादौ सैह भवत्पुनः ततो विघोम्रग्रामशासनान् शनैरभि ततो विराड जायत विराजौ अतिपुरुषः स जातौ अचरित पश्चात् भूमिर्मथो पुरः तस्मात् जगन्नाथ सर्वभूतरजसामानि जग्निरे छन्दाग्मुषि जग्निरे तस्मात् जतु तस्मात् अजावयः तं जग्नम्बर हेगे मोक्षं जातमग्रह तेन देवा अयजन्त साध्यारकयसजे यत्पुरुषं व्यसतो कतिधा व्यकल्पयन्न मुखं किं स्यात् यदि किं बाहु किमुरुपादा उच्यते ब्राह्मणो समुखमासीत् बाहो राजन्यः कृत उरुसद्वशः पद्भ्यां गौक्षुद्रो अजायतः चंद्रमा मनसो जात चक्षुः सूर्यो अजायतः श्रोत्राद् वायुष प्राणश्च मुखार्जग्निरजायतः नाभ्यासिदन्तरिक्षकुशिरश्नोर्जोः समवर्तत पद्भ्यां भूमिः दिशः श्रोत्रा तथा लोकान् अकल्पयन् यद्गुरुखेन हविखा देवा मदवसन्तो सासीदर्यं ग्रीष्मैद्म शरदुः सप्ताशासन् परिदयति सप्तसमिधः क्रतः देवाजन्तन्वानाम् अबध्वं पुरुषं पशुं जग्नेन जग्नमयजन्त देवास्थानि धर्माणि प्रथमान्यासन् तेहनाकं महिमान सचन्द्र यत्र पूर्वे साध्या शान्तिदेवा
हरिः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात्। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पत्ये नीचे उग्राय च कपर्दिने महादेवाय भीमाय त्र्यंबकाय शिवाय च ईशानाय मगनाय नमस्ते मगधादिने कुमार गुरुवे निजगेवाय वेद से पीनाकिने हविस्वाय सत्यायाम वेसदा विलोहिताय धूम्राय व्याधिने न पराजिते नित्य निर्जाय शूलिने दिव्य चक्षुषे हंते गोप्त्रे नेत्राय स्यादाय सूर्य अतिजा भिका भद्रे सर्वदेव सुताय नमः वृषभजाय मुंडाय जटिने ब्रह्मचारिणे तप्तमानाय शल्ये ब्राह्मणाय जीताय तो विश्वात्मने नमो नमस्ते सत्यायाम भूतानां प्रभवे नमः पंचभुक्ताय सर्वाय शंकराय शिवाय च नमस्तु वाचपते प्रजानापते नमो विश्वपते महतांपते नमः नमः सहस्रशीर्षाय सहस्रभुजने सहस्रनेत्रपादाय नमः शांघाय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय भक्तानुकपने सिद्धान्नो प्रभु एवं श्रुत्वा महादेव वासुदेव साधूनां प्रसादात् तदा शास्त्रोपलभ्यते। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात्। हरिः ॐ स्वस्ति न इन्द्रो रजस्रवाः स्वस्ति न पूर्वा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ वयं पृथिव्याम् ओषधियुपयो दिव्यरन्तरिक्षपयोदां पयस्वति पदिशन्तु मध्यमो विष्णोरराटमसि विष्णोर्श्रेष्ठो विष्णोर्सुरसि विष्णोर्ध्रुवोऽसि विश्वमति विश्वे त्वाम्। ॐ अग्निर्देवता वायो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्र देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातां प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवसुमां भवद्भवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कल्विकणाय नमः बलाय नमः बलवधनाय नमः सद्बुद्धाय नमः मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोर घोरेभ्यो नमस्ते अस्तु रुद्रुपेभ्यः तद्गुरुहाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। तद्गुरुहाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानां सर्वविद्यानामि सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ शिवो नामासि स्वधिष्ठे पिता नमस्तु हिमां मामिकमेकादाय गाय स्वर्गाय सूर्याय। ॐ विश्वानि देव सवितदुरितानि परासुव जदुरदन्न आसुव। ॐ जो शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्ति सर्वगो शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि यतोह समिहसे ततो नो अभयं कुरुः सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्याम्। ॐ शान्ति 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 सुशान्तिर्भवतु सर्वारिशान्ति भवतु। अनेन पूजन पूर्वक रुद्राभिषेक कर्मणाकुतेन्द्री भवानी शंकराचार्य श्री सोमनाथ महादेव प्रियंतान नमः। अभिषेक स्नानान्ते शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते आचमनीयं समर्पयामि। ओम भूर्भुवः स्वः साम सदाशिवाय मृत्युंजय महादेवाय नमः। सोमनाथ महादेव
सुगंधद्रव्याणि लिप्तांग ओम भूर्भुवः स्वः साम सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव भगवान आकाशे सुगंधद्रव्याणि लिप्तांग ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनात् मृत्योर्मुक्षीमामृतात् ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनात् मृत्योर्मुक्षीमामृतात् ओम भूर्भुवः स्वः साम सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव वस्त्रोपवस्त्रं समर्पयामि यज्ञोपवीतं समर्पयामि ओम भूर्भुवः स्वः साम सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव प्रत्यक्ष यज्ञोपवीतं समर्पयामि चंदन श्रीखंडं चंदनं चैव नानागन्धविलेपनं सुरशिष्टं चंदनं प्रतिगृहीताम् अबिलञ्च गुलालञ्च सुभाचन्दनमेव च नानाविधिप्रकारेण पूजितं परमेश्वर भस्मं समर्पयामि ओं भूर्भुवः स्वः साम सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव भस्मं समर्पयामि चोखतळेदी अक्षतां समर्पयामि ऋतुकालोद्भवानि पुष्पाणि समर्पयामि पुष्पमालां समर्पयामि सेवन्तिका बकुलचम्पकपाटलब्धे पुन्नागजादिकरवेलरसालपुष्पं भूर्भुवः स्वः साम सदाशिवाय मृत्युंजय महादेवाय नमः सोमनाथ महादेव पुष्पमालां समर्पयामि यथाशक्ति बिलिपत्राणि समर्पयामि श्रीदलां त्रिगुणाकारं त्रिनेत्रं दयायुधं त्रिजन्मपापसंहारम् एकबिलिपत्रं शिवार्पणं त्रिदलं द्विगुणाकारं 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 त्रिनेत्रं दयायुधं त्रिजन्मपापसंहारम् एकबिलिपत्रं शिवार्पणम् ओम नमः शिवाय एकादश पूजनम डाबात में चौका तो भी रखवा चंदन वाला करी बबे दाना भगवान में ओम नमो भगवते उमादेव्ये नमः शंकर प्रियाय नमः पार्वत्यै नमः गौर्यै नमः काल्यै नमः कालिंद्यै नमः कोट्यै नमः विश्वधारिणे नमः शिवाय नमः अघोराय नमः पशुपतये नमः सर्वाय नमः विरूपाक्षाय नमः विश्वरूपाय नमः त्र्यंबकाय नमः कपर्दिने नमः भैरवाय नमः सुरपाण्ये नमः ईशानाय नमः महेशाय नमः थांग पूजा ईशानाय नमः पादियो पूजयामि शंकराय नमः जंदे पूजयामि शिवाय नमः जानुनि पूजयामि सुरपाण्ये नमः गुल्पम पूजयामि शंभवे नमः करि पूजयामि स्वयंभुवे नमः गुह्यं पूजयामि महादेवाय नमः नाभि पूजयामि उदरं पूजयामि ओम सर्वतोमुखाय नमः पार्थ पूजयामि ताण्वे नमः तन्नो पूजयामि नीलकंठाय नमः कंठं पूजयामि शिवात्मने नमः मुखं पूजयामि त्रिनेत्राय नमः नेत्रं पूजयामि नागभूषणाय नमः शिर पूजयामि व्याप्ति उदयदेव देवाधिदेवाय सर्वांगं पूजयामि सौभाग्यदविनानि समर्पयामि
ધૂપમ દર્શયામી, દીપમ દર્શયામી, નિવેદ્યામ નિવેદયામી. જે કાંઈ ભગવાનને ઘરેથી નિવેદ લાવ્યા ભગવાનને ધરી દેવું. નિવેદ્યામ નિવેદયામી. નિવેદની ઉપર પાણી છાંટાઈ નાખી દેવા. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાત. इति ध्यानमुद्रां समर्पयामि. ગ્રાસ મુદ્રામ સમર્પયામિ. પોતાનો ડાબો હાથ પોતાના મોઢા પર આડો રાખી જમણા હાથથી ભગવાનને જમાડવા એવી મનમાં ભાવના કરવી. ઓમ પ્રાણાય સ્વાહા, ઓમ વ્યાનાય સ્વાહા, ઓમ ઉદાનાય સ્વાહા, ઓમ સમાનાય સ્વાહા. ભોજતામ પરમેશ્વર. ચાર વખત નીચે પાણી મૂકી દેવાનું. મધ્યે પાણી સમર્પયામિ. હસ્તપક્ષાલમ સમર્પયામિ. મુખપક્ષાલમ સમર્પયામિ. કરોદ નમસ્કારામ સમર્પયામિ. મુખે આચમનિયમ સમર્પયામિ. જમી લીધા પછી ભગવાનને મુખવાસ આરસે ફોંગી ફલમ તાંબુલમ સમર્પયામિ. મુખવાસાર છે ફોંગી ફલમ તાંબુલમ. પાન બેડી હેલ ચેલવી સોપારી. મુખવાસાર છે ફોંગી ફલમ તાંબુલમ સમર્પયામિ. હિરણ દક્ષિણામ સમર્પયામિ. યથાશક્તિ દક્ષિણા વગર હિરણ દક્ષિણામ સમર્પયામિ. નિરંજનમ સમર્પયામિ. આરાર્તિકમ. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાત. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાત. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાત. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાત. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાત. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાત. આરાધિકમ. કર્પૂરગૌરામ કરુણાવતારામ સંસારસારામ ભુજગેન્દ્રહારામ સદા વસંતામ હૃદયારવિંદે ભવામ ભવાની સહિતામ નમામિ. મંગલમ ભગવાન શંભો મંગલમ વૃષધ્વજ મંગલમ પાર્વતીનાથો મંગલાય તનો હરિ. સર્વમાંગલ્ય માંગલ્યે શિવે સર્વાર્થ સાધિકે શરણ્યે ત્રંબકે ગૌરી નારાયણી નમોસ્તુતે. નારાયણી નમોસ્તુતે. આરતી નીચે મૂકતી ફરતી પાણી પ્રદક્ષિણા કરતી. યાની કાની ચ પાપાની તાની જન્માંતરક્ષ પ્રદક્ષિણામ પદે પદે. ફૂલ લઈ આરતી પોતે ઉતારી ભગવાનની ઉપર ચડાવી દેવું. ફૂલે હિ દેવ વંદનમ. હાથેથી આરતી દેવ વંદનમ દેવ વંદનમ. પોતે આરતી લેવી આત્માભિવંદનમ. એથી હસ્તપક્ષાલમ. હાથ ધોઈ નાખવા. મંત્ર પુષ્પાંજલિ. બીલીપત્ર ફૂલ હાથમાં થોભી રાખો. એટલે મંત્ર પુષ્પાંજલિ. હરે ઓમ જગ્નેન જગ્નમય જાંત દેવાસાની ધર્માની પ્રથમાન્ય સન્ન તેહનાકમ મહિમાન સચંદ્ર જત્ર પૂર્વે સાધ્યા શાંતિ દેવારે. ઓમ રાજાધિરાજાય
प्रसताय नम वैवर्णाय कुरुमहे सम्मे काम कामाय मयम कामेश्वरो वैष्णवणो ददातु कुबेराय वैष्णवाय महाराजाय नमः। ओम स्वस्ति साम्राज्यं भोज्यं स्वैराज्यं वैराज्यं पारमेष्टं राज्यं महाराजा माधिपत्यं समंच पर्यायाति साच्या सार्वभौम मन्ना धातुपराधातः पृथ्वे समुद्र पर्याये कराणिति तदश्लेषः श्लोको विगीतो मारुता परिवेष्टारो मरुत्वाग्रे काम पे देवा सभाजिति ओम विश्रुतो क्षुरुतो विश्रुतो मुखो ओम बोलो विद्या बुद्धि धनेश्वर्या पौत्र पौत्रादि संपदां पुष्पांजलि प्रदानेन देहि मे वांछितं परम। ओम भूर्भुवः स्वः साम्ब सदाशिवाय मृत्युंजय महादेवाय नमः। सोमनाथ महादेव मंत्र पुष्पांजलिं समर्पयामि। सप्ताशासन परिदयति सप्तसमिधः क्रतः देवा जन्धन्वानाम् अभद्वं पुरुखं पशुं व्याजोड्य राखवा रक्ष रक्ष महादेव रक्ष त्रैलोक्य रक्षकं भक्तानाम् अभयं कर्ता सात्रा भुवनात् वृद्धं वरन्देहि वाञ्छितं वाञ्छितेन अनेन फलदानेन फलदोस्तु सदा मम इति प्रार्थनापूर्वक नमस्कारां करोमि। सौराष्ट्रे सोमनाथं च मल्लिकार्जुनम् उज्जैनां महाकालम् ओंकारं ममलेश्वरं प्रहल्यां वैजनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धेतु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारं धृष्मेशं च शिवालये एतानि सायं प्रातः पठे नर सप्त जन्म कृत पाप स्मरणेन विनश्यति। आवाहनं न जानामि तवार्चनं पूजा चैव न जानामि क्षमस्व परमेश्वर अन्यथां शरणं नास्ति त्वमेव शरणं मम तस्माद् कारुण्य भावेन रक्षस्व परमेश्वर। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुख संपन्ति पुण्यो हौतौ दर्शनात् मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरं यत्पूजितं मया देव परिपूर्ण तदस्मुते। ओम नमः शिवाय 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 ओम नमः पार्वती वदे हर हर महादेव हर सोमनाथ महादेव की जय। महालक्ष्मी अष्टकम् इंद्रोवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शंखचक्र गदाहस्ते महालक्ष्मी नमोस्तुते। नमस्ते गरुडारूढे कौलासुरभयंकरी सर्व पाप हरे देवी महालक्ष्मी नमोस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्ट भयंकरी सर्व दुख हरे देवी महालक्ष्मी नमोस्तुते। सिद्धि बुद्धि प्रदय देवी भुक्ति मुक्ति प्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते। आद्यंतर हिते देवी आद्य शक्ति महेश्वरी योग जय योग संभूते महालक्ष्मी नमोस्तुते। स्थूल सूक्ष्म महारुद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते। पद्मासन स्थिते देवी परब्रह्म स्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोस्तुते। श्वेतांबर धरे देवी नानालंकार भूषिते जगत्स्थिते जगन्माता महालक्ष्मी नमोस्तुते। महालक्ष्मी अष्टकं स्तोत्रं य पठे भक्तिमान नर सर्वसिद्धिमाप्नोति राज्यप्राप्नोति सर्वदा। एक काले पठे नित्यं महापाप विनाशनम द्विकाले पठे नित्यं धन धान्यं समन्वितः त्रिकाले पठे नित्यं महाशत्रु विनाशनम। श्री महालक्ष्मी भवे नित्यं प्रसन्ना वरदा शुभ इति श्री इंद्रकृत महालक्ष्मी अष्टकं स्तोत्रं संपूर्णम्। बोलिए
महालक्ष्मी प्रसन्नोऽस्तु। रत्ने कल्पितमासनं हिमजले स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदं मोदाङ्कितां चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते तदकल्पितां गृह्यतां सौवर्णे मणिरत्नखण्डरचिते पात्रे धुतां पायसां भक्षां पञ्चविधिपयोदधियुतं अनकां शाकानामयुतं जलं रुचिकरं कर्पूरकाण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भगत्यां प्रभो स्वीकुरु छत्रं चामर्योरुगं व्यजनकं चादर्शकां वीणां भैरीमृदङ्गकाहलकला गीतं च नोचं तथा साष्टाङ्गप्रणतिर्श्रुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाग्रहाणं आत्मा त्वं गिरिजामति सहचरः प्राणशरीरं गुहा पूजा चे विषयोपभोगरचनां निद्रा समाधिस्थिति संसारपदयोर्प्रदक्षिणविधि स्तोत्राणि सर्वाङ्गी यत्कर्मं करोमि तत्तदखिलं सम्बोधवाराधनां करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्दे श्री महादेव शंभु शरणे पड़ी मागु घड़ी रे घड़ी कष्ट कापो दया करी दर्शन शिवयापो तमे भक्तो ना दुख हरनारा शुभ सौनु सदा करनारा हूँ तो માંદમતી તારી અકળ ગતિ કષ્ટ કાપો દયા કરી દર્શન શિવ આપો અંગે ભસ્મ સ્મશાન નિચોડી સંગે રાખો સદા ભૂત ટોળી बाले तिलक कर्यु कंठे विष धर्यो अमृत आपो दया करी दर्शन शिव आपो नेति नेति जावेद कहे छे मारू चितळू त्या जावा चहे छे सारा जग मां छे तू वसुधारा मां शक्ति आपो दया करी दर्शन शिव आपो हूँ तो एकल बांध प्रवासी छता वाचम के उदासी थाक्यो मथी रे मथी कारण मळतु नथी समजण आपो दया करी दर्शन शिव आपो आपो दृष्टि माते ज अनोखो सारे सोशी मा शिव रूप देखो मारा मन वसो आवी हइये हसो शांति सापो दया करी दर्शन शिव आपो भोळा शंकर भव दुख कापो नित्य सेवानु शुभ फल आपो टाळो मान मद गाळो गर्व सदा भक्ति आपो दया करी दर्शन शिव आपो।
આપો અંગે શોભે છે રુદ્રની માળા કંઠે લટકે છે બોરી કાળા તમે ઉમિયાપતિ અમને આપો મતી કષ્ટ કાપો દયા કરી દર્શન શિવ આપો શંભુ શરણે પડી માગુ ઘડી રે ઘડી કષ્ટ કાપો દયા કરી દર્શન શિવ આપો કાયેન વાચા મનસેન્દ્રિયવા બુદ્ધ્યાત્મના વા પ્રકૃતિ સ્વભાવ કરોમિ અદ્ય સકલં પરસ્મે નારાયણાયેતિ સમર્પયામિ મંગલં ભગવાન શંભો મંગલં વૃષધ્વજ મંગલં પાર્વતીનાથો મંગલાય તનો હરિ સર્વમાંગલ્ય માંગલ્યે શિવે સર્વાર્થ સાધિકે શરણ્યે ત્રંબકે ગૌરી નારાયણી નમોસ્તુતે નમઃ પાર્વતી પદે હર હર મહાદેવ હર સોમનાથ મહાદેવ કી જય નમઃ શંભવાય ચ મયો ભવાય ચ નમઃ શંકરાય ચ મયસ્કરાય ચ નમઃ શિવાય ચ શિવતરાય ચ શંભ સદાશિવાય મૃત્યુતિ મહાદેવાય નમઃ ત્રાહિ મામ શરણાગતિમ જન્મ મૃત્યુ પીડિતમ કર્મ બંધનેન